न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान्यः समे प्रियः समशत्रौ च मित्रे च तदा मानावमानयोः शीतोष्ण सुखदुःखेषु समः संगवर्जितः तुल्यनिन्दा तुलीमौनी संतुष्टो येन केनचित् अनिकेतः स्थिरमती भक्तिमान् मे प्रियो ये तु धर्म्यामृतमिदं यदोक्तं पर्युपासते सिद्धदानमत्परमा भक्तास्ते अतीव मे प्रिया भाष्यं गोदृश्यते यत् मनुष्याणां रक्षणनिमित्तं प्रियजातं तत्प्राप्यः कर्मयोगी न दृश्यते यच्च प्रियं तत्प्राप्य न द्वेष्टे यच्च मनुष्याणां शोभनिमित्तं बाध्यापुत्रवित्तक्षयादिकं तत्प्राप्य न शोचति तदादिकम् अप्राप्तं न कांक्षते यच्च मनुष्याणां हर्षनिमित्त भार्यावित्तादि तत् अप्राप्तं च न कांक्षति इत्यर्थः शुभाशुभ परित्यागी पापवत् पुण्यस्यापि बन्धहेतुत्व विशेषात् उभय परित्यागी यः एवं भूतो भक्तिमान् समे प्रियः अद्वेष्टा सर्वभूतानां इत्यादिना चतुर्मित्रादिषु द्वेषादिरहितत्वम् उक्तम् अत्र तेषु सन्निहितेष्वपि समचित्तत्वं तथापि अतिरिक्तो विशेष उच्यते आत्मनि स्थिरमतित्वेन निकेतनादिषु अशक्तः इति अनिकेतः तदेव मानापमानादिषु अपि समः एवं भूतो भक्तिमान् समे प्रियः धर्म्यं च अमृतं च इति धर्म्यामृतं यदुत्प्राप्य समं प्रापकं भक्तियोगं यदोक्तं मय्यावेश्य मनो ये माम् इत्यादिना उक्तेन प्रकारेण उपासते ते भक्तादितरां मे प्रियाः इति श्रीमद्भगवद्रामानुजाचार्यविरचिते श्रीमद्भगवद्गीताभाष्ये 12ोऽध्यायः।